प्रेरणादायिका स्त्रीत्वकथा लक्ष्मणपत्नी उर्मिला। उर्मिला राजा जनकस्य पुत्री सीतायाः अनुजा च आसीत्। तस्याः विवाहः लक्ष्मणेन सह अभवत्। उर्मिलायाः पुत्रौ महाबलौ रत्नांगद चंद्रकेतुः। यथा सीतामाता वनं गच्छन् श्रीरामेण सह गन्तुम् अनुमतिं याचितवती, तथैव उर्मिला अपि लक्ष्मणेन सह गन्तुम् इच्छां प्रकटितवती। उभयोः भगिन्योः तर्कसमानः आसीत्। उभे स्वधर्म स्वामीमार्गम् अनुसृत्य प्रख्यातवत्यौ। ते भर्तुः सुखदुःखयोः सहभागिताम् अत्यन्तं महत्वपूर्णं मन्यते स्म। श्रीरामचन्द्रः सीताम् अनुमतिं दत्तवान्, परन्तु लक्ष्मणः उर्मिलां परं कर्तव्यस्य पाठं पाठितवान्। लक्ष्मणः उक्तवान् यत् सः भगवान् श्रीराम माता सीतायाः सह तेषां सेवायै रक्षणाय च वनं गच्छन् अस्ति। उर्मिला सान्निध्यात् तस्य कार्ये बाधकतायाः अथवा कार्यक्षमतायाः अभावस्य संभावना अस्ति। द्वितीय, लक्ष्मणः स्वस्य अनुपस्थितौ स्वस्य त्रयाणां मातॄणाम् उत्तरदायित्वम् उर्मिलायै समर्पितवान्। एव प्रकारेण माता सीता 14 वर्षाणि यावत् श्रीरामस्य संगमे भवितुं सौभाग्यं प्राप्तवती, परन्तु उर्मिला 14 वर्षाणि यावत् भर्तुः विरक्ता अभवत्। उर्मिला नानाकलाविशेषज्ञा कर्तव्यपरायणा च आसीत्। पत्युः विरहस्य 14 वर्षाणां दीर्घकालं सहितुम् अत्यन्तं कठिनम् आसीत्। यदा तस्याः मनः खिन्नः आसीत्, तदा सा पशुपक्षिभिः सह सहानुभूतिपूर्वकं समयं यापितवती। मनसः मन्दिरे प्रियस्य प्रतिमा स्थापयित्वा सर्वभोगान् परित्यागं कृत्वा स्वजीवनं योगपूर्णं कृतवती। उर्मिला लक्ष्मणयोः परस्परं स्नेहं शुद्धं सद्गुणयुक्तः आध्यात्मिकः च आसीत्। माता उर्मिला स्वपुत्रद्वयम् असाधारण प्रतिभया अलङ्कृतवती। भगवान् श्रीरामः अपि उभयोः बालकयोः व्यक्तित्वेन प्रभावितः आसीत्। सः अवदन्, इमौ कुमारौ सौमित्रे तव धर्मविशारदौ अंगदस्य चंद्रकेतुश्च राज्यार्थे धार्तविक्रमौ। अर्थात, हे लक्ष्मण, उभौ पुत्रौ बलवन्तौ राज्यरक्षणाय शूरौ धर्मविदां च। भगवान् श्रीरामस्य आदेशेन कुमारद्वयस्य कृते अंगदी यापुरी चंद्रकांता नगरं स्थापितम्। मैथिली शरणगुप्तेन साकेत महाकाव्ये उर्मिलायाः व्यक्तित्वस्य अनुपमं चित्रणं कृतम्। उर्मिला सर्वदुःखं सहित्वा अपि भर्तुः कर्तव्ये कदापि बाधिता न अभवत्।
अपि तु सा स्वसुरगृहे सर्वेषाम् उत्तरदायित्वं स्वीकृत्य स्वस्य कर्तव्यस्य पालनं कृतवती। धन्या सा उर्मिला। धन्यवादः।